अन्त्यपर्यन्तं मम रवस्तु आगच्छति, ध्वनिः श्रूयते खलु, तर्हि एतत् मया ग्रहणीयं तु न। इतः अपि भविष्यति, क्लेशो नास्ति। आगच्छति खलु, तर्हि एतद् अपेक्षितं चेत् एवं पार्श्वे संस्थापयामि, गृहीत्वा किञ्चित् कष्टाय भवति। हस्तयोः बन्धः इव भविष्यति। अस्तु, एरनेकाचो संयोगपूर्वस्य करोति वा ध्वनिग्रहणं? सूत्रार्थः पठितः भवद्भिः? पठित्वा आगतः। अत्र किमर्थं सूत्रार्थः पठित्वा आगन्तुं सूचितः इत्युक्ते कश्चन अन्वयेव विशेषः अस्ति अत्र। इतः पूर्वं सूत्रं तत्तु कौमुद्याम् अष्टाध्याय्याम् इणो यण्, इतः यण् इत्यनुवर्तते, अतः अनेन यण् विधीयते। यदि पूर्वसूत्रम् अजिष्णुधातु इति स्यात् एतेनापि इयङेव विधीयेत, तर्हि यण् विधीयते, परन्तु अनुवृत्तिः शक्या। कस्मात्? अजिष्णुधातुभ्रुवां योर्यङुमङौ इत्यस्मात्। यतः धातोरित्यस्य तु अनुवृत्तिः क्रियते। अस्तु, अजिष्णुधातुभ्रुवाम् इत्यत्र एका षष्ठी अन्ते श्रूयते, तर्हि इदं समस्तमिति तु बुध्यते। अजिष्णुधातुभ्रुवाम् इति एकं पदं, तर्हि एकस्मिन् पदे एकः न्यायः अस्ति। सः न्यायः कार्यद्वयं यदा विधीयते तदा। अत्र एकयोगनिर्दिष्टानां सह वा प्रवृत्तिः सह वा निवृत्तिः इति न्यायः, संयोगशिष्टन्यायः। अत्र एकयोगः, एकेन योगः, एकेन सम्बन्धेन निर्दिष्टः अयम्। अजिष्णुधातुभ्रुवाम् इति वर्तते, समासोऽप्यस्ति अत्र। तर्हि इतः अस्माकमपेक्षा केवलं धातोरस्ति, तदा अग्रिमपरिभाषा द्रष्टव्या। क्वचिदेकदेशोऽप्यनुवर्तते, तावतः एव स्वरितत्वप्रतिज्ञा बलात्। कथं ज्ञायते स्वरितत्वमस्ति इति? व्याख्यानादेव ज्ञायते। इदानीं तु अन्यथा अवगन्तुं न शक्यते। एवतावतापि मयापि न गृहीतम् अयं स्वरितः इति स्वरविशेषो वा, अयं स्वरितः इति कश्चन दोषविशेषो वा। यतोहि तत्र भाष्ये व्यञ्जनदोषाः स्वरदोषाः इति केचन दोषाः पठिताः, एणीकृतः अम्बूकृतः इत्यादिरूपेण, संवृतः कलः ध्मातः इत्यादिरूपेण केचन दोषाः पठिताः। तर्हि तेषु दोषेषु अयमप्येकः दोषो वा संवृतः इति दोषः न स्यात्, परन्तु स्वरश्चेत् त्रैस्वर्यपाठे तदा तदा स्वरितस्तु भवति। कः अधिकारः कः न, कः अनुवर्तते कः न इति कथं तैः बुद्धमिति मया न बुध्यते। इदानीं तु व्याख्यानादेव अवगम्यते इति स्वरितेनाधिकारः इत्यत्र उक्तमेव। अस्तु, तर्हि तावतः एव स्वरितत्वप्रतिज्ञाबलात् अत्र धातोः इत्यस्य अनुवृत्तिर्भवति। तर्हि एः इवर्णस्य अनेकाचः, एः अनेकाचः असंयोगपूर्वस्य यण् धातोः एतावदस्ति अत्र। धातोरित्यावर्तते, धातोरिति आवर्तते, एकं एकत्र अवयवषष्ठी, एकत्र स्थानषष्ठी। एकं संयोगस्य विशेषणम्, एकं इकारस्य अङ्गस्य विशेषणम्। इकारान्तः यः धातुः, एवम् इकारः इति धातोर्विशेषणम् इति कृत्वा तत्र किं लब्धम्? इकारान्तधातुः इति लब्धम्। पूर्वं संयोगस्य विशेषणं, तर्हि धातोः संयोगः इति लब्धम्। तत्रापि इदानीं क्लेशः, एकस्तु अनुवृत्तावेव क्लेशः, तत्र तु परिहारः कृतः। तदेव क्वचिदेकदेशोऽप्यनुवर्तते, सापि एका परिभाषा। तावतः एव स्वरितत्वप्रतिज्ञाबलात् अनुवर्तते सा। द्वितीयः कः दोषः?
ह्यः यथा पृष्टं एकदेशे अन्वयः न शक्यः, पदार्थः पदार्थेन अन्वयति, पदार्थैकदेशे अन्वयः न भवितुमर्हति। तर्हि अत्र किं पदमस्ति? संयोगपूर्वस्य इति पदमस्ति। संयोगपूर्वस्य असंयोगपूर्वस्य, संयोगः पूर्वः यस्य सः संयोगपूर्वः, न संयोगपूर्वः असंयोगपूर्वः तस्य असंयोगपूर्वस्य इत्येतदेकदेशभूत संयोगशब्देन सह कस्य अन्वयः? धातोरन्वयः, अवयवषष्ठ्यर्थक धातोः अन्वयः। तर्हि धात्ववयव संयोग पूर्वः इति लब्धम्। एवं तर्हि धातोः संयोगेन अन्वयः इति कृत्वा संयोगः धातुः अनयोः सम्बन्धे घटिते धात्ववयव संयोगः लब्धः। सः क्व तिष्ठति इति पृष्टे पूर्वं तिष्ठति। तर्हि धात्ववयव संयोगः पूर्वं यस्य, यस्य कस्य? अन्यपदार्थः प्रधानः अस्ति। तर्हि कस्य इति चेत् इकारस्य, अन्यपदार्थः अत्र इकारः। तर्हि धात्ववयव संयोगः पूर्वः यस्य, कस्य? इकारस्यैव। न विद्यते धात्ववयव संयोगः पूर्वः यस्य, सोऽपि कः? इकारः एव। तर्हि धात्ववयव संयोग पूर्वः न भवति यः इवर्णः इति एतावता लब्धम्। यः इवर्णः इति न, यः इत्यनेनैव अन्यपदार्थत्वेन लब्धः इवर्णः, तस्य व्याख्या कृता यः इवर्णः इति। एवम् अथवा व्याख्येयं चेत् पुनः इकारस्यापि आवृत्तिः कर्तव्या भवति। यदि पुनः द्विः अपेक्षा तर्हि आवृत्तिः करणीया भवति। तदपेक्षितं नास्ति, अन्यपदार्थत्वेनैव कः लभ्यते? इकारः लभ्यते। तर्हि धात्ववयव संयोगपूर्वः न भवति यः इवर्णः, अनन्तरम् इवर्णान्तः यः धातुः, यतोहि धातुः एकस्य धातोः इवर्णेन अन्वयः कृतः, इवर्णः धातोर्विशेषणं। तर्हि इकारान्तस्य धातोः एवं खलु, तादृशस्य अङ्गस्य, अङ्गाधिकारे अस्ति, तादृशस्य अङ्गस्य अजादौ प्रत्यये परे, अचीत्यनुवृत्तं ततः अङ्गेन प्रत्ययः आक्षिप्तः, तत्र सप्तम्यन्तत्वाद् अजादौ इति लब्धम्। अजादौ प्रत्यये परे यङं बाधित्वा किं विधीयते? यण् एतेन सूत्रेण विधीयते। कुमारी शब्दः प्रकृतः। अनेकाचः इति पदं त्यक्तम्। अनेकाजिति अङ्गस्य विशेषणं, धातोः इति आवृत्तम् एकत्र अन्वितं संयोगे, अपरत्र अन्वितम् इकारे। तर्हि अवशिष्टं किं? किम्? अनेकाजिति तु तथैव अवशिष्टं, तत्र क्वापि अन्वयः दर्शितः नास्ति। विशेष्यं वर्तते अङ्गम्, अधिकारेण उपस्थितम् अङ्गं, तेन सह कस्य अन्वयः? अनेकाच्कत्वस्य अन्वयः, न एकाच् अनेकाच्। तर्हि अङ्गस्य धातौ एकाच् न विशेषणं, यतोहि तृतीयधातुपदं नास्ति अस्माकं निकटे। यस्य अनेकादित्यस्य अन्वयः भवेत्, तृतीयं धातुपदं नास्ति। अस्तु, तदपि आवर्त्यताम्। द्विवारं तु स्वीकृतवान्, पुनरेकवारं करोतु इति चेत् न, तथा क्रियते चेत् दोषः अस्माकं। प्रधिशब्दे एव दोषः, प्रधिशब्दे एव दोषः। किञ्च अनेकाचः धातुः, अनेकाच् धातुः ईकारान्तः प्रायः साक्षात् तु न लभ्यते। अनेकाच् धातुः ईकारान्तः प्रायः न लभ्यते। यदि करणीयं पुनः तत्र सनाद्यन्ता धातवः औपदेशिकधातून् त्यक्त्वा आतिदेशिकान् धातून् उत्पाद्य तत्र अनेकाजङ्गं, यथा कुमारी, कुमारी इति इदानीं धातुः, परन्तु सः औपदेशिकस्तु धातुर्नास्ति। एवं खलु, स तु सनाद्यन्ता धातवः इत्यनेन धातुः, तथैव आनेयं भवति। अतः अत्र धातुरिति न आवर्तितम्, अङ्गविशेषणं तत् प्रध्यादौ यणः विवक्षितत्वात्। तस्मात् धात्ववयव संयोगपूर्वो न भवति यः इवर्णः, तदन्तः यः धातुः, तदन्तस्य अनेकाचः अङ्गस्य। तर्हि इवर्णान्त धातु घटित अनेकाचः अङ्गस्य यण् भवति इति सूत्रार्थः फलितः।
अचि परे अजादौ प्रत्यये परे तत्तु अनुवर्तमान तदेव इदानीं विचार्यते कथं कथं कुत्र लब्धं कुत्र अन्वेति तत्र एका शंका जागर्ति उत्सर्गः कः उत्सर्गद्वयमस्ति अत्र इकोर्णचीति यणपि उत्सर्गः अथवा अचिष्णुधातुभ्रुवां योर्यङ्मङौ इत्यप्युत्सर्गः तर्हि द्वाभ्याम् उत्सर्गाभ्यां प्राप्तिः कस्य प्रकृते इकोर्णचीति तु न प्राप्नोति यङाबाधात् तर्हि इयङि प्राप्ते अयमारभ्यते एवं इयं क्व प्राप्यते इयं क्व प्राप्यते इवर्णो वर्णान्तस्य धातोः एव अभवत् प्रकृतस्य विवक्षायां नुप्रत्ययान्ते वयं किं न कुर्मः यणं न कुर्मः अनेन सूत्रेण भ्रूशब्दस्यापि अनेन यणं न कुर्मः तर्हि इवर्णान्तस्य धातोः इयङि प्राप्ते अयं यण् आरभ्यते सम्यक् वा तर्हि उत्सर्गः यत्र उत्सर्गः अपवादः अनयोः किं लक्षणम् यत्कर्तृक अवश्य प्राप्तो यः विधिरारभ्यते स तस्य अपवादः तर्हि इयं कर्तृक अवश्य प्राप्तौ एवं खलु सर्वत्र इयङेव प्राप्तः तत्कर्तृक अवश्य प्राप्तो यः विधिः यण् विधिरारभ्यते सः यण् विधिः तस्य कस्य इयङः अपवादो भवति इति नियमः तर्हि इयं कुत्र भवति इकारान्तस्य धातोः तर्हि यणपि कुत्र भवेत् इकारान्तस्य धातोः सम्यक् वा एवं तर्हि धातोः इति आवृत्तिर्मास्तु एकमेव धातुपदम् अलमस्माकं कुत्र अन्वयं करोतु अवयवषष्ठ्या संयोगेन सह अन्वयं करोतु कः सूत्रार्थः धात्ववयवसंयोगपूर्वो न भवति यः इवर्णः किमपि मा वदतु यण् तु कस्य भवति इकारान्तस्य धातोरेव भवति एतावदेव वदतु किं धात्ववयवसंयोगपूर्वो न भवति यः इवर्णः अपि मास्तु कस्य यण् प्राप्तः इवर्णस्य एवं उवर्णे न भवेदिति वक्तुं वयं किं स्वीकुर्मः इवर्णः इति वदामः इवर्णे इदं सूत्रं न प्रवर्तेत इत्येतदर्थं किं वक्तव्यं भवेत् इवर्णः इति योजनीयं परन्तु तत्रापि सूत्रमस्ति ओस्सुपि यदि उवर्णस्य यण् तर्हि सुप्येव इति तन्नियमं करोत्येव तर्हि अन्यत्र तु यण् एतेन कर्तुं न शक्यः तर्हि अन्ततः अवशिष्टं किम् इवर्णे एव तस्मात् अग्रिमसूत्रभागस्य अपेक्षा नास्ति अस्माकं किं सूत्रं धात्ववयवसंयोगपूर्वो न भवति अनेकाच् तस्य यण् अंगं यस्य अनेकात् यस्य च धात्ववयवसंयोगः पूर्वं नास्ति तस्य यण् भवति इति एतावदेव वदामः धातुः इति आवृत्तिः सर्वं नापेक्षितम् एवं खलु एवं यदि वदति तर्हि हरिशब्दे कुतः यण् न भवति हृञ्हरणेति धातुरस्ति तस्य इन् वा इ वा प्रत्ययः हर् गुणे हर् इ हरि इति जातम् अत्र धातोरवयवसंयोगः पूर्वमस्ति वा नास्ति अनेकाजस्ति वा अयम् अस्ति इकारः अस्ति तर्हि यण् स्यात् इति शङ्का न कार्या भवता अयम् इकारः धातोर्नास्ति इकारः धातोर्नास्ति हृ धातु प्रत्ययस्य अयम् इकारः भवता इयं हरिशब्दे क्रियते वा न क्रियते किमर्थं न क्रियते धात्ववयवः इकारः नास्ति अस्ति वा नास्ति तर्हि हरिशब्दे यण् कर्तुं शक्यो वा न तर्हि उत्सर्गापवाद अपवादभावेन एव किं कर्तुं शक्यते
हर्यादिषु शब्देषु यण् वारयितुं शक्यः। अनेकात् चेदपि यण् न भवति, इयम् एव न प्राप्तः इति कृत्वा। एवं खलु? परन्तु एषः दोषः तदा परिहृतो भवति यदा अयम् अपवादः इति निश्चयः भवति। हा, वर्णान्तेषु ओस्सुपि इति भिन्नं सूत्रं नियामकमस्ति खलु? हा, सुपि एव, अजादौ सुपि एव। हा, अपवादत्वं निर्णीतं चेत् किं भवितुमर्हति? यत्र उत्सर्गः प्रवर्तते तत्रैव अपवादः इति वक्तुं शक्यते। परन्तु अयम् अपवादः इति कदा निश्चयः भवति? यदा सूत्रार्थस्य निश्चयो भवति, यदा सूत्रस्य अर्थनिश्चयो भवति। एवं खलु? आद्गुणः इत्यस्ति, अवर्णादचि परे गुणः एकादेशः स्यादित्युक्तं। ततः वृद्धिरेचि इत्यस्ति, अवर्णादेचि परे वृद्धिरेकादेशः स्यादिति सूत्रार्थः यदि निश्चितः तर्हि गुणः वृद्धिरपवादभूतः इत्यवगम्यते। वृद्धिसन्धिरपवादः। परन्तु यावत्पर्यन्तं सूत्रार्थस्यैव निश्चयः नास्ति तावत्पर्यन्तं कः उत्सर्गः कः अपवादः इति कथं वा वक्तुं शक्यते? वक्तुमेव न शक्यते। तर्हि अस्माभिरादौ किं करणीयं? सूत्रार्थः निश्चेतव्यः, ततः परं निर्धारः कर्तव्यः कस्य अयम् अपवादः इति। सूत्रार्थस्तु भवता इदानीं कथं स्वीकृतः? धात्ववयवसंयोगपूर्वः न भवति यः इवर्णः अनेकाच्च तस्य अंगस्य यण् भवति, एतावानेव स्वीकृतः। कः सूत्रार्थः स्वीकृतः? धात्ववयवसंयोगपूर्वः न भवति यः इवर्णः अनेकाच्च तस्य अंगस्य, तर्हि अंगमनेकाच् इति अन्वितः। तर्हि हरिशब्दोऽपि धात्ववयवसंयोगपूर्वो नास्ति, तस्य अन्ते इकारोऽस्ति, अनेकाजपि अंगमस्ति, तर्हि अत्र यण् स्यात्। इदानीं भवतु, यण् भवतु, अपेक्षितं वा? हरि इत्यत्र नापेक्षितम्। एवं सूत्रार्थः यदि अन्यथा कृतः, हरिशब्दे एरनेकाचो संयोगपूर्वस्य इति सूत्रं चरितार्थम्। हरिशब्दे एरनेक प्रवृत्तिमर्हति खलु? दुष्टं रूपं भवति वा साधु भवति वा इति मा पश्यन्तु, अत्र शक्यते खलु, सूत्रार्थस्तु अन्वितः। तर्हि हरिशब्दे किं सूत्रं चरितार्थम्? एरनेकाचो संयोगपूर्वस्य इति सूत्रं चरितार्थम्। चरितार्थं चेत् अपवादः भवितुमर्हति वा? न। अत्र इयं नैव प्राप्तः अस्ति। तर्हि यत् कर्तृक इयं कर्तृक अवश्यप्राप्तिरस्ति वा हरि औ इत्यत्र? नैवास्ति। तर्हि इयं कर्तृक अवश्यप्राप्तौ इति वक्तुं न शक्यते। न शक्यते चेत् यणयम् इयङः अपवादः एव न भवति। तर्हि भवता किं कर्तव्यं? सूत्रार्थः योग्यरीत्या निश्चयितव्यः, तदानीं किं सिद्ध्यति? अस्य कः उत्सर्गः कश्च अपवादः इति भवति। यतः सूत्रार्थः एव भिन्नः खलु। सूत्रयोः उद्देश्यभूतं क्षेत्रं समानं चेत् उत्सर्गापवादभावः, अन्यथा इदानीं सवर्णदीर्घस्य गुणः अपवादो वा? अथवा गुणस्य सवर्णदीर्घः अपवादो वा? गुणस्य सवर्णदीर्घः अपवादः अस्ति अकारस्य अकारे परे। वृद्धेः विषये चिन्त्यते चेत् वृद्धेः सवर्णदीर्घः अपवादः भवति वा? कथं? वृद्धि एचि परे विधीयते, सवर्णदीर्घः इकि परे अकि परे विधीयते, संभावना एव नास्ति। सूत्रार्थस्य समानदेशीयत्वमेव नास्ति। तर्हि उत्सर्गापवादभावः सिद्ध्यति वा? न। तद्वदिदानीं जातम्। एकः कुत्र कार्यं करोति? कस्मिंश्चिदपि इकारे कार्यं कर्तुं शक्नोति, अपरस्तु धातावेव प्रवर्तते। तर्हि कस्मिंश्चित् इकारे यः शक्नोति सः अन्यत्र चरितार्थः। तर्हि द्वयोः शास्त्रयोः एकत्र प्राप्तौ इदानीं विप्रतिषेधः भवितुमर्हति, उत्सर्गापवादभावस्तु भवितुं नार्हति।
एवं तर्हि भवता अयम् अपवादः इति वक्तव्यं चेत् आदौ सूत्रार्थः निर्णेतव्यः। तर्हि सूत्रार्थः निर्णेतव्यश्चेत् कथं कर्तव्यं? धातोरित्यस्य आवृत्तिं कृत्वा इकारेपि तस्य अन्वयं कृत्वा इकारान्तस्य इत्येतद् धात्ववयवगत इकारे योजयित्वा, एवं खलु, इकारोऽप्ययं धात्ववयवः इति सम्पाद्य एव सूत्रार्थः निर्णेतव्यः। यदा इकारः धात्ववयवः तदानीं किं जातं? पूर्वस्मिन् सूत्रेपि इकारः धात्ववयवः, इदानीमपि इकारः धात्ववयवः इति कृत्वा उभयोः समानदेशत्वं सिद्धम्। अतः उत्सर्गापवादभावः भवितुं शक्नोति। वा? इतः अन्येपि विषयाः सन्ति, पश्यामः। अचिष्णुधातु इति सूत्रे द्वन्द्वनिर्देशेऽपि धातुरेव इह सम्बध्यते न तु श्नुभ्रुवौ। कुतः? असम्भवात्। इकारः उकारः, अत्र श्नु इत्यत्र उकारः, भ्रू इत्यत्र उकारः, सूत्रे उपात्तः इकारः, एः यण् विधीयते। तर्हि इकारस्य विधीयमानः यण् श्नुभ्रुवोर्भवितुं नार्हति। अतः एकदेशे स्वरितत्वप्रतिज्ञां कल्पयित्वा अन्वयः न क्रियते। अथवा अनुवर्तते पूर्णं चेदपि असम्भवात् अन्वयः न क्रियते। मार्गद्वयं, पूर्णमनुवर्तते, असम्भवात् अन्वयो न भवति, अथवा तावदेव स्वरितत्वं तदेव अनुवर्तते, तस्यैव अन्वयो भवति। धातुग्रहणञ्च आवृत्त्या उभयोर्विशेषणं संयोगस्य च अङ्गस्य च इति। एवं इकारस्यापि अङ्गे विशेषणत्वं, धातुना सह च विशेषणत्वं, धातुरपि अङ्गे विशेषणम्, इकारान्तम् अङ्गम्, इकारान्तः एव धातुः, तयोः साम्यं। व्याचष्टे धात्ववयवसंयोग इत्यादिना तत्र धातुना संयोगस्य विशेषणात् इह यण् उन्म्यौ उन्म्यः। एवं धातुना संयोगस्य विशेषणात् अङ्गस्य न। संयोगः इत्येतत् इवरणेन सह भूत्वा अङ्गविशेषणं न, किन्तु कस्य विशेषणं? धातुमात्रस्य विशेषणं। तेन किं लब्धम्? उदित्युपसर्गः, नीत्ययं धातुः। तर्हि तकार नकारयोः संयोगः अस्ति चेदपि संयोगः केवलधातोर्नास्ति, धातोः अस्ति। इदानीं कथं? तत्र संयोगसंज्ञायां पक्षद्वयम् आगतं, स्मरन्ति वा? संयोगान्तस्य लोपः इति सूत्रं पठितं वा अत्र मनोरमायां? न पठितम्। अस्तु, संयोगान्तस्य लोपः इत्यत्र अन्तग्रहणं किमर्थम् इति शङ्का। अन्तग्रहणं किमर्थमपेक्षितं? संयोगस्य लोपः इति सूत्रं करोतु। संयोगस्य लोपः, संयोगस्य लोपः इत्युच्यते चेत् येन विधिस्तदन्तस्य, येन विधिः तदन्तस्य, तर्हि अन्तस्यैव खलु लोपः भवति। संयोगः इति कस्य विशेषणं? प्रकृतेर्विशेषणं। ततः किं लब्धं? संयोगान्तस्यैव लोपो भवति इति लब्धं। संयोगान्तः कः? सुदुधुयु इति। तत्र सुदुधुयु इत्यस्य लोपो वा? न, अलोन्त्यस्य, षष्ठीनिर्दिष्टस्य अन्त्यस्य यकारस्य लोपः, सर्वं सिद्धं खलु। पुनः किमर्थं सूत्रे संयोगान्तस्य लोपः, अन्तग्रहणं किमर्थम् इति शङ्का आगता। तदा तत्र किञ्चिदिव निरूपणं कृतं मनोरमाकारेण। संयोगसंज्ञायां पक्षद्वयं केषाञ्चिदस्ति। संयोगः इति द्वयोर्द्वयोर्भवति इति कश्चित् पक्षः, एकैकस्यापि भवति इति अपरः पक्षः। एकैकस्यापि भवति, स तु त्यक्तः पक्षः, कदाचित् सोऽपि पक्षः स्वीकृतः, तं पक्षमादायैव अत्र अन्तग्रहणस्य प्रयोजनं दर्शयति दीक्षितः। एकैकस्यापि संयोगसंज्ञा भवति इति। दृशत् करोति इत्यत्र तकारककारौ निकटौ, दृशत् करोति। अत्र तकारककारयोः अचा अव्यवधानमस्ति, अतः तयोः तकारककारयोः संयोगसंज्ञा भवति। तकारककारयोः संयोगसंज्ञा अस्ति, सर्वस्मिन् पक्षे अस्ति।
तत्र तकारस्यापि संयोगसंज्ञा अस्ति ककारस्यापि संयोगसंज्ञा अस्ति इति केषाञ्चित् मतं। तदानीम् इदानीं दृशत् इति संयोगान्तं पदं रामात् भवति इति अस्ति चेदपि रामात् भवति अत्र धकार भकारौ स्तः रामादिति पञ्चम्यन्तं पदं दकारस्यापि यदि संयोगसंज्ञा अस्ति तर्हि रामादित्यत्र अन्ते संयोगो अस्ति तर्हि संयोगान्तस्य पदस्य लोपः लोपो वा दकारस्य तन्न भवेत् इत्येतदर्थं कश्चन तत्र विचारः कृतः। संयोगसंज्ञा भवति चेदपि तादृशौ द्वौ अपेक्षितौ संयोगौ अन्तौ यस्य सः संयोगान्तः एकः न समासे अपि द्विभक्त्या द्विवचन विभक्त्या समासः संयोगः अन्ते इति न संयोगौ अन्तौ यस्य प्रकृते एकः एव संयोगः अस्ति रामाद् दकारः एकः संयोगः अस्ति वर्णद्वयं संयोगः नास्ति सुदुधुयु इत्यत्र धुयु वर्णद्वयम् अन्ते अस्ति संयोगौ अन्तौ इति शक्यते इति काचित् विचारणा कृता भवतु प्रकृते स तु एकः पूर्वपक्षे समाधानार्थं यत्नः एकस्य वर्ण संयोगसंज्ञा भवति इति पक्षे अयं समाधानार्थं यत्नः एकस्य न भवति इत्येव भाष्यं संयोगः इत्यत्र महतीयं संज्ञा क्रियते अतः द्वयोर्वा त्रयाणाम् इति भाष्यकारेण नोक्तं यत्रापि बहूनां तत्रापि द्वयोः इत्येव उक्तं यतोहि त्रयाणां संयोगसंज्ञां स्वीकृत्य किमपि कार्यं व्याकरणशास्त्रे नास्ति कार्यं नास्ति कार्याभावात् न दीयते संज्ञा एवं प्रकृते इदानीम् उत् नि इत्यवस्थायां द्वयोः संयोगसंज्ञा अपेक्षिता तर्हि द्वौ अत्र संयोगसंज्ञकौ द्वयोः अत्र संयोग इति एका संज्ञा तर्हि तकार नकारौ योजयित्वा एकसंयोगसंज्ञा भवति तर्हि संयोगस्य अवयवः केवलः धातुर्नास्ति संयोगसंज्ञा यस्य वर्तते तदवयवः केवलः धातुर्नास्ति तद्भिन्नोऽप्यस्ति इति कृत्वा धात्ववयवसंयोगः अयं न तस्मात् अत्र यण् भवति इति साधितम् इदं मूले एव अस्ति एवं खलु अस्तु अनन्तरम् अङ्गविशेषणं तु इत्यादि सिद्धये धातुः इति अङ्गस्य विशेषणं तर्हि अङ्गं कीदृशं धात्वन्तं तर्हि इवर्णः तर्हि तत्र कीदृशः धात्ववयवः इति किमर्थमुच्यते इति पृष्टे हरि हरयः इत्याद्यर्थं हरिं हरि इत्याद्यर्थं वा किं तत्र किमर्थं हरिमिति पर्यन्तं गतम् इति तु नास्ति वक्तुं किमपि कारणं हरि इत्यत्रापि वक्तुं शक्यम् इदं सर्वम् अवगम्यते खलु इदानीमेव उक्तम् अत्र ईकारः धातोरवयवः नास्ति अतः यदि वयं सूत्रे द्वितीयधातुपदं न स्वीकुर्मः तर्हि अत्रापि यण् प्रसज्यते इति यदि हि धातुना अङ्गं न विशेष्यते तस्यैव विवरणं यदि धातुना अङ्गं न विशेष्यते तर्हि यथा प्रध्यं प्रध्यः इत्यादौ यण् भवति यथा प्रध्यं प्रध्यः इत्यत्र यण् भवति तथा हरिं हरीन् इत्यत्रापि यण् स्यात् इति उदाहरणं प्रदर्शितम् अग्रे धात्ववयवसंयोगपूर्वको न भवति यः इवर्णः तदन्तत्वात् अङ्गस्य सम्यक् हरिशब्देपि धात्ववयवसंयोगपूर्वः इकारः नास्ति इकारान्तम् अङ्गं तु अस्ति अनेकाजप्यस्ति तस्मात् यणः अतिप्रसक्तिः इति एतावान् एरनेकाचो इत्यस्य मूलभागः शब्दरत्नकारः अन्यानपि विषयान् चिन्तयति उभयोर्विशेषणमिति व्याख्यानान् लक्ष्यानुरोधाच्च एकदेशान्वयेपि सौत्रत्वात् वृत्तिरिति भावः सविशेषणानां वृत्तिर्न वृत्तस्य च विशेषणयोगो न तर्हि अत्र किमस्ति
धातोरिति विशेषणं संयोगस्य विशेषणं, धातोरिति संयोगस्य विशेषणं, संयोगः इति समासस्य एकदेशभूतः पूर्वपदं। तर्हि अत्र संयोगमात्रे धातुरिति विशेषणं यद्यस्ति तर्हि समासः भवितुमेव नार्हति। यदि समासः एकदा जातः तर्हि संयोगः इत्येतन्मात्रे धातुशब्दस्य अन्वयः भवितुं नार्हति इति दोषः। सविशेषणानां वृत्तिर्न वृत्तस्य असंयोगपूर्व इति समासः जातश्चेत् तदैकदेशे संयोगमात्रे धातु इत्यस्य अन्वयः न इति खलु वक्ति। यथा वृद्धस्य राजपुरुषः इति न भवति, वृद्धस्य राज्ञः पुरुषः अथवा राजपुरुषः इति मात्रं, वृद्धस्य इति नास्ति। परन्तु लक्ष्यानुसारात् सौत्रत्वात् अत्र अन्वयः उच्यते। उन्याविति अत एव अत्र किञ्चित् किं दर्शयति, किमर्थं दीक्षितेन्द्रेण एवम् अन्वयः दर्शितः इत्यत्र उपोद्बलकं दर्शयति। कथमन्वयः दर्शितः? संयोगमात्रे धातोरन्वयः कृतः। कथं कृतः इत्यत्र किञ्चित् भाष्यं गमकत्वेन दर्शयति। तत्र वार्तिकं स्वरपूर्वा पदपूर्वा च उपधा इति वक्तव्यम् इति किञ्चित् वार्तिकं। स्वरपूर्वा पदपूर्वा च इति। स्वरपूर्वा नाम अन्वयः कथं कर्तव्यः? यस्य ईकारस्य यनिष्ठः, यस्य ईकारस्य यनिष्ठः ततः पूर्वं यः वर्णः ततः प्राक् स्वरो भवेत् अथवा पदान्तरं भवेत् इति तस्य वाक्यस्य अर्थः। स्वरपूर्वा पदपूर्वा च उपधा। उपधा इत्यत्र कः अर्थः? उपधा इत्युक्ते अलोन्त्यात् पूर्वोपधा। तर्हि योऽयम् इकारः तस्मात् पूर्वः वर्णः उपधासंज्ञकः ततः पूर्वं, तर्हि इकारस्य उपधायाः पूर्वं किं भवेत्? स्वरो भवेत् अथवा पदं भवेत्। यथा यथा उदाहरणं कथं दास्यामः? कुमारी शब्दः, कुमारी इति धातु। कुमारी इत्यत्र ईकारस्य पूर्वं रेफोऽस्ति, ततः पूर्वम् आकारः अस्ति। तर्हि यस्य यणपेक्षितः तस्य यः उपधा रेफः ततः प्राक् किमस्ति? स्वरः अस्ति। तर्हि अयं स्वरपूर्वः। उन्नी शब्दे उत् नि इति वर्तते। उत् नि, यद्यपि संयोगः अस्ति अथापि उत् नि इति वर्तते। कस्य यणपेक्षितः? ईकारस्य यणपेक्षितः। तस्य उपधा नकारः। ततः पूर्वं किमस्ति? यद्यपि स्वरो नास्ति अथापि पदान्तरमस्ति। एवं खलु? तर्हि स्वरपूर्वा पदपूर्वा च उपधा यस्य तादृशस्य इकारस्यैव यण् भवति इति वार्तिककारेण उक्तम्। तस्य प्रत्याख्यानं कथं कर्तुं शक्यते? एवं व्याख्यानं क्रियते चेत् संयोगः इति कस्य विशेषणं? धातोः विशेषणं। तर्हि धात्ववयवसंयोगः इत्युच्यते चेत् उन्नी इत्यत्रापि दोषो नास्ति, कुमारी इत्यत्रापि दोषो नास्ति, उभयथापि दोषमार्जनं संभवति इति कृत्वा भाष्यकारेण इदं त्यक्तं, वाक्यं त्यक्तम्। अतः इदमुपोद्बलकं भवति समासानन्तरमपि केवलसंयोगमात्रे धातुशब्दस्य अन्वयः भवितुम् अर्हति इत्यत्र। अवगतं वा? पश्यन्तु, अत एव स्वरपूर्वा पदपूर्वा च उपधा यस्य इवर्णस्य तस्य यण् इत्यर्थकं वाक्यं किं? स्वरपदपूर्वोपधस्य इति वार्तिकं संगच्छते। एवम् अग्रे उक्त उपायेन प्रत्याख्यातम् इत्यन्यत्। भो, इदं प्रत्याख्यातम्, इदं वार्तिकं त्यक्तं भाष्यकृता। तर्हि कथं त्यक्तम्? एवं व्याख्यानं स्वीकृत्य त्यक्तं, नापेक्षितमिति नोक्तम्। अयमर्थः अन्यथा सिद्धः इति उक्तं। कथम् अन्यथा सिद्धः इति चेत् संयोगमात्रे धातुविशेषणत्वात् इति। इदानीं सः प्रश्नः, उत्सर्गसमानदेशाः अपवादाः भवन्ति इति विचिन्त्य किञ्चित् सः पृच्छति। न च अपरोपि अत्र एकः प्रश्नः,
सशङ्कचक्रो हरि स्वरपूर्वा पदपूर्वा च उपधा इति इत्यनेन उन्नी शब्दे यण् वारणं भवेत्, कुमारी शब्दे यण् भवेत् इति खलु इच्छा। अयमर्थः संयोगे धातोर्विशेषणत्वे धातुविशेषणं। तर्हि धात्ववयवकृतः संयोगः अस्ति चेत् यण् न भवति, अन्यः संयोगः अस्ति चेत् यण् भवति। तस्मात् उन्नी शब्दे यण् भवति। इष्टं सिद्धम्। तर्हि यो अर्थः वार्तिकेन साध्यः सः एवं कृत्वा साधितः, तस्मात् वार्तिकं नापेक्षितम् इति प्रत्याख्यातः। सूत्रार्थः एव अयम्। तर्हि इदानीं सशङ्कचक्रो हरिः इति वाक्यं यदि श्रूयते, हरिशब्दार्थः कः इति अवगम्यते, विष्णुः इत्यवगम्यते। अशङ्कचक्रो हरिः इत्युच्यते चेत् तदानीमपि हरिशब्दस्य विष्णुरित्येव अर्थः अवगम्यते। अन्यथा शङ्खचक्रपदयोः वैयर्थ्यप्रसङ्गः। यदि हरिशब्देन सिंहः वानरो वा गृह्यते तर्हि अशङ्खचक्रः इति किमर्थं वक्तव्यम्? एवं तत्र किं विप्रयोगश्च साहचर्यं विरोधिता इत्यादि एकः शक्तिग्रहसाधकः कश्चन श्लोकः अस्ति। अनेकार्थकेषु प्रसंगे तात्पर्यं केन अर्थेन ग्रहणीयम् इत्यत्र संयोगः अपि कारणं, विप्रयोगः अपि कारणं। संयोगः संश्लेषः, विप्रयोगः तदभावः। अवत्सा सवत्सा इत्युच्यते। अवत्सा वत्सेन सहिता, वत्सेन रहिता, सवत्सा वत्सेन सहिता। का इति चेत् धेनुः इति बुध्यते। वत्सशब्दस्य धेनु किं पुत्रे प्रसिद्धिः, अवत्सा इत्यनेन तर्हि धेनुरेव प्रसिद्धः। तर्हि तद्वदत्रापि अशङ्कचक्रो हरिः सशङ्कचक्रो हरिः इति उभाभ्यामपि हरिशब्देन कुत्र तात्पर्यग्रहः सम्पाद्यते? विष्णावेव तात्पर्यग्रहः सम्पाद्यते। तर्हि भवतापि अत्र किं स्वीकृतं? धात्ववयव संयोगपूर्वः न भवति इत्युक्तं खलु। धात्ववयव संयोगपूर्वः न भवति कः? इवर्णः इत्युक्तं। तर्हि अन्ते पुनः उपलभ्यमानः इवर्णः कः भवेदित्यवगम्यते? धातोरेव भवेदित्यवगम्यते। यथा तत्र सशङ्कचक्रो हरिः इति वाक्येनापि हरिशब्दस्य विष्णुरिति अवगम्यते। अशङ्कचक्रो हरिः इत्युच्यते चेत् अद्य अयं विष्णुः शङ्खचक्रादिकं त्यक्त्वा आगतवान् इत्येव अवगम्यते। तर्हि अत्र हरिशब्दार्थः वाक्यद्वयेनापि विष्णुरित्येव यथा अवगतः, तथा धात्ववयवसंयोगपूर्वः न भवति इति कथनेन यः इकारः सः धातोरेव भवेदित्यवगम्यते। सः धातोरेव भवेदित्यवगम्यते चेत् किमर्थं धातुपदम् आवर्त्यते भवता? नहिव युक्तन्यायस्येत्यपेक्षया विप्रयोगः अपि तात्पर्यग्राहकः भवति इति। अयम् इकारः कीदृशः इत्युक्ते धात्ववयवः एव इति गमयति। नैवयुक्तन्यायेन अत्र किं लभ्यते? अयं धातुर्भवेदिति गम्यते, इकारः धातोर्भवेदिति न गम्यते। संयोगः धात्ववयवकः न भवेत्, परन्तु तत्र धातुर्भवेत् इत्यवगम्यते। परन्तु इति लभ्यते इति तस्य आशयः। अधातुरित्यस्ति चेत् लभ्यते। अत्र किं नास्ति, पर्युदस्य मानत्वं नास्ति। धातुना सह कस्य अन्वयः? संयोगस्य अन्वयः, संयोगपूर्वत्वस्य अन्वयो नास्ति। एवं खलु? पूर्वशब्देन अन्यपदार्थस्य धातुना सह अन्वयः अस्ति यदि, तर्हि इकारः धातोरिति लभ्यते स्म। परन्तु अत्र केवल संयोगे धातोरन्वयः। अतः संयोगभेदः एव धातुना साधयितुं शक्यः। तर्हि अत्र तस्य अयं विचारः अयं कः? अतः सा लिखति धात्ववयवसंयोगपूर्वत्वस्य धात्ववयव इकारे एव सम्भवेन। एवं धात्ववयवसंयोगपूर्वत्वं कस्य भवितुमर्हति? धात्ववयव इकारे एव भवितुमर्हति। तस्मात् अन्यस्य इकारस्य भवितुमेव नार्हति इति सः चिन्तयति। सः तथा चिन्तयति।
संभवेन संयोगवत् विप्रयोगस्यापि विशेषावगति हेतुत्वेन, विशेषावगति हेतुत्वम् इत्युक्ते तात्पर्यग्राहकत्वं, विशेषावगति हेतुत्वेन तद्भिन्नस्यापि, तद्भिन्नस्यापि इत्युक्ते धात्ववयव संयोग पूर्व भिन्नस्यापि इकारस्य कीदृशत्वं भवति, धात्ववयवत्वमेव भवति इति सः पृच्छति। धात्ववयवस्यैव ग्रहणात् प्रकृते दोषः न भवति, अतः भवता द्वितीयं धातुपदं न स्वीकर्तव्यम् इति न च वाच्यम्। कुतः? कश्चित् शब्दः अस्ति तन्त्री इति। संयोगः यथा विशेषस्य ज्ञानस्य कारणं, यथा सशङ्कचक्रो हरिः, अत्र हरिशब्दस्य विष्णुरित्यर्थः शङ्कचक्राभ्यां बुध्यते। तद्वत् शङ्कचक्र अभावः अस्य हरेः इति कथ्यते चेदपि अयं हरिः विष्णुरित्यवगम्यते। अन्यथा शङ्कचक्रपदे किमर्थे? व्यर्थे। तस्य योजनेन किं लभ्यते? अद्य शङ्कचक्रस्य अभावः, अभावः इत्युक्ते विप्रयोगः। तर्हि अभावोऽपि हरिशब्दे किं जनयति? विष्ण्वर्थबोधं जनयति। तद्वदत्रापि धात्ववयव संयोगपूर्वः कस्य भवितुमर्हति? धात्ववयव इकारे भवितुमर्हति। तर्हि धात्ववयव संयोगपूर्वः न भवति, कः सः? धात्ववयवः एव इकारः भवति। यथा संयोगः अस्ति तस्मात् कः लभ्यते? धात्ववयव संयोगवान् इकारः लभ्यते। संयोगः इत्यनेन इदानीं संयोगः अपेक्षितः। धात्ववयवेन संयुक्तः कः भवति? धात्ववयव इकारो भवति। तर्हि धात्ववयव संयोगेन त्यक्तः कः भवति? धात्ववयव इकारः एव भवति इति सः चिन्तयति। एवं विचिन्त्य तस्य प्रश्नः। परन्तु उदाहरणं दर्श्यते तन्त्री इति। तन्त्री, अत्र कः धातुः? तत्रि इति धातुः। तत्रि कुटुम्बावधारणे इति धातुः। तत्रि इदित्वा नुं भवति। इकारः धातोः लुप्तः, सः नावशिष्यते। इदित्वात् नुं भवति। तत्र ह्यः यः इन् इति आगतः प्रत्ययः औणादिकः, तेन इन् प्रत्यये तन्त्री इति रूपं सिद्ध्यति। अत्र पश्यन्तु, धात्ववयवस्य संयोगः अस्ति। तुतु रेफस्य तिर तरेफयोः संयोगो अस्ति। धात्ववयव संयोगः अस्ति, पुरतः इकारोऽप्यस्ति, परम् अयम् इकारः धातोर्वा? इन् प्रत्ययस्य। भवता पूर्वं किम् उक्तं? धात्ववयव संयोगः यद्यस्ति तर्हि इकारोऽपि कस्य भवति? धातोर्भवति इत्युक्तम्। अत्र अस्ति वा? नास्ति। एवं हरिशब्दे विपरीतं दर्शयति। धात्ववयव संयोगो नास्ति, हृ धातुः तस्य इन् प्रत्ययः। धात्ववयव संयोगो नास्ति, इकारः धातोर्भवति वा? नास्ति, सोऽपि प्रत्ययस्य। एवञ्च भवता यदुक्तं संयोगवत् विप्रयोगस्यापि तात्पर्यग्राहकत्वमस्ति, परन्तु प्रकृते न। प्रकृते तथा शक्तिग्रहः एव न जातः। कुतः? धात्ववयव संयोगे सति पुरतः वर्तमानः सर्वोऽपि इकारः यदि धातोः स्यात्, एवं खलु? यदि धात्ववयव संयोगानन्तरं श्रूयमाणः इकारः सर्वः धातोरेव भवति इति नियमः यदि स्यात्, तर्हि भवता एवं वक्तुं शक्यते स्म, धात्ववयव संयोगभाववान् अपि पुरतः इकारः धातोरेव भवति इति। परन्तु प्रथमपङ्क्तिरेव दुष्टा अस्ति। भवतः व्याप्तिग्रहः एव दुष्टः अस्ति। कथं दुष्टः? सर्वः धात्ववयव संयोगवान् इकारः धातोः न भवति। यथा तत्री तन्त्री इत्यत्र, तत्र तत्रि इति धातोः इदित्वात् नुमि इप्रत्यये तत्रि तन्त्री इति रूपं सिद्ध्यति। तत्रि धातोः तन्त्री इति रूपं सिद्ध्यति। अत्र योऽयम् इकारः, तस्मात् पूर्वं धातोरवयव संयोगः अस्ति, परन्तु इकारे धातुत्वं नास्ति। अतः भवता यत्र यत्र धूमः तत्र तत्र वह्निः इति यथा शक्तिग्रहः सम्पाद्यते, व्याप्तिग्रहः सम्पाद्यते,
तथा तथा यत्र यत्र धात्ववयवसंयोगः तत्र तत्र धातौ इकारः इति वक्तुं न शक्यते, अथवा तत्र तत्र इकारे धातुत्वम् इति वक्तुं न शक्यते व्यभिचरितत्वात्। एवं खलु, व्यभिचारः दर्श्यते तत्र इत्यत्र। तस्मात् धातोरित्यावर्त्य एव अयमर्थः साध्यः, अन्यथा अयमर्थः न सिद्ध्यति। तदुक्तम्। न च धात्ववयव संयोगपूर्वत्वस्य धात्ववयव इकारे एव संभवेन संयोगवत् विप्रयोगस्यापि विशेषावगति हेतुत्वेन तद्भिन्नस्यापि, तद्भिन्नस्यापि नाम धात्ववयव संयोगपूर्व भिन्नस्यापि धात्ववयवस्यैव ग्रहणात् न दोषः इति न च वाच्यम्। प्रकृते नास्ति इत्येव, शक्तिग्राहकत्वं प्रकृते नास्ति इत्येव। व्याप्तिग्रहः जातश्चेत् शङ्खचक्रवान् हरिः सर्वदा विष्णुरेव अन्यः न इति यदि, तर्हि शक्यते अशङ्खचक्रो विष्णुः इत्यनेन हरिः इत्यनेन विष्णोर्ग्रहणम्। यदि हरिशब्दवाच्यः मृगः कश्चन शङ्खचक्रवान् स्यात् तर्हि शशङ्खचक्रो हरिः इत्यनेन विष्णोर्ग्रहणं न भवति, व्याप्तिग्रहः दुष्टः। अत्र तु व्याप्तिग्रहः दुष्टः इति। तन्त्रीः इत्यादौ धात्ववयवसंयोगपूर्वस्य अधात्ववयवस्यापि सम्भवात्। एवम् इति एकः विषयः। द्वितीयः इदानीं पृष्टः, उत्सर्गसमानदेशाः अपवादाः भवन्ति। अचिष्णुधातुभ्रुवाम् इत्यस्य अयम् अपवादः इत्युक्ते अयमपि कुत्र प्रवर्तते, धातावेव प्रवर्तते। तस्मादपि धातुग्रहणं नापेक्षितमिति शङ्कां कृत्वा तस्य परिमार्जनम् अस्माभिः कृतम् इदानीमेव। कथं कृतम्? आदौ अपवादः अयं निश्चेतव्यं चेत् सूत्रार्थः सिद्धः भवेत् इति। तदत्र पुनः उच्यते, तदेव उच्यते। का उत्सर्गसमान तदस्ति, पुस्तके एव अस्ति। परिमाणाख्यायां सर्वेभ्यः इति सूत्रे भाष्ये अजपावपि संज्ञायामेव, तत्र प्रसङ्गः सः उत्सर्गसमानदेश अपवादा भवन्ति इति वाक्यस्य प्रसङ्गं वर्णयति। कुत्र? परिमाणाख्यायां सर्वेभ्यः, अत्र पूर्वं अकर्तरिचकारके संज्ञायाम् इति सूत्रमस्ति, अतः अत्रापि संज्ञायाम् इति सम्बध्यते इत्याशयः। किमस्ति? अजपावपि संज्ञायामेव यथा जातीयकः उत्सर्गः तज्जातीयकेन अपवादेन भवितव्यम् इत्युक्तम्। यथा जातीयकः उत्सर्गः तथा जातीयकः अपवादः इत्यस्य कः अर्थः? उत्सर्गसमानदेशः अपवादः इत्युक्तं। तन्मूलकेन कः न्यायेन? उत्सर्गसमानदेश अपवादाः इति न्यायेन तु अत्र निर्वाहः न शक्यः। अत्र निर्वाहः न शक्यः। कुतः न शक्यः? सूत्रार्थसिद्धेः प्राक् उत्सर्गापवादभावस्य न निश्चयः इति कृत्वा। अंगांशे तदसंबंधे, अंगांशे इत्य कस्य संबंधः? धातोः। अंगांशे यदि धातु संबंधं न कल्पयामः तर्हि एतस्य सूत्रस्य हरिशब्देपि प्रवृत्तिरस्ति, तस्मादयम् अपवादः एव न भवति इति कृत्वा प्रकृतस्य अन्वयः न शक्यः। अंगांशे तदसंबंधे हरिमित्यादावपि तत्प्राप्त्या यण् प्राप्त्या अथवा एरनेकाचो इति सूत्रप्राप्त्या तेन येन न प्राप्त्यभावेन, हरिशब्दे चरितार्थता अस्ति। चरितार्थता अस्ति चेत् यत्कर्तृकावश्यप्राप्तो यः विधिरारभ्यते स तस्य अपवादः इति नियमस्य अन्वयः न भवति। अतः येन न प्राप्तिन्यायस्य अभावेन तदपवादत्वस्यैव अभावात्, तदपवादत्वं नाम इयङ् अपवादत्वस्यैव अभावात्। कुतः? इयङ् अप्राप्तियोग्ये हरिशब्दे यण् चरितार्थः इति कृत्वा। यद्यपि प्रत्यासत्या, प्रत्यासत्या नाम सन्निकटः सः एव अस्ति, सन्निकटः इयङ् अस्ति। तत् किञ्चित् एवं योजयामः, सः तस्यैव अपवादत्वं सर्वं परिकल्प्य किञ्चित् व्याख्यानं कुर्मः तुष्यतु दुर्जनन्यायेन। किञ्च तत्र गमकमप्यस्ति, इको गुणवृद्धि इति सूत्रं भगवता कृतं।
वृद्धि इत्यत्र कथं वृद्धधातोः क्तिन् प्रत्ययः वृद्धधातोः क्तिन् वृद्धधातुरस्ति इकारोप्यस्ति अस्ति वा न क्तिनः इकारोप्यस्ति धात्र इको गुणवृद्धि इत्यत्र इयं कृतवान् वा भाष्यकारः अर्थात् सूत्रकारः इयं कृतवान् वा न कृतवान् यणं कृतवान् वा तदपि न कृतवान् तर्हि इको गुणवृद्धि इति निर्देशात् सोऽपि धातुरेव गृह्यते अस्ति खलु इको गुणवृद्धि द्विवचन यद्यपि प्रत्यासत्या वदति यत् इको गुणवृद्धि इति निर्देश उपष्टब्धया उपष्टम्भकं किञ्चिदस्ति धातोरेव इकारो भवेत् इत्यादिकं कथम् इको गुणवृद्धि इति निर्देश उपष्टब्ध्या धात्ववयवसंयोगपूर्वभिन्नस्य धात्ववयवस्यैव ग्रहणम् इति हरिमित्यादो न दोषः तथापि स्पष्टप्रतिपत्तये आवृत्तिरेव आश्रिता इति दिक् स्पष्टप्रतिपत्ति यद्यपि संभावना अस्ति कथञ्चित् कृत्वा व्याख्यानं सम्भवति कथं कुर्मः वयम् इको गुणवृद्धि इत्यस्ति अत्र संयोगः अस्ति वा न वा संयोगस्तु अस्ति परन्तु किं कृतः धात्ववयव कृतो नास्ति धात्ववयवे कृतो वा नास्ति तत्सर्वं स्वीकृत्य अन्यानि प्रमाणानि स्वीकृत्य सूत्रार्थम् आवृत्तिं विनापि कल्पयितुं शक्नुमः इको गुणवृद्धि वृद्धधातोः क्तिन् प्रत्ययः ततः अग्रे औ प्रत्ययः अस्ति यण् न कृतः यङपि न कृतः अस्माभिः यङपि न कृतः यङपि न कृतः तस्मात् तद् वयम् उपष्टम्बकत्वेन स्वीकृत्य सूत्रार्थम् एवमेव वर्णयामः धात्ववयवसंयोगपूर्वो न भवति यः इवर्णः तदन्तः यः धातुः तस्य अनेका च हङ्ग सर्वमेवमेव व्याख्यानं कुर्मः सूत्रार्थः एवमेव लभ्यते धातोरित्यस्य आवृत्तिं विना कथं लभ्यते एतत् सर्वं स्वीकृत्य इति केवलं न अचिष्णुधातु इत्यत्र तस्य अपवादत्वम् एतस्य भवेत् लक्ष्यमेतं साधनीयम् इति सर्वं चिन्तयित्वा प्रधियौ इति न भवेत् प्रध्यौ इति भवेत् इति सर्वं चिन्तयित्वा सूत्रार्थमेवं कल्पयितुं शक्नुमः परन्तु एतावत् कल्पनीयं खलु तदपेक्षया आवृत्त्या व्याख्यानमेव लघुभूतं स्पष्टप्रतिपत्तिकरञ्च एवं यद्यपि भाष्यकारेण बहुत्र प्रत्याख्यानं क्रियते सूत्रस्य भाष्यकारः इदानीं प्रथमतया मुखनासिका वचनोनुनासिकः अत्रापि प्रत्याख्यानमस्ति मुखग्रहणं प्रत्याख्याति प्रत्याख्यानं करोति इत्यस्य कः आशयः बहुबुद्धि उपयोगः क्रियते चेत् सूत्रस्य अपेक्षा नास्ति परन्तु सर्वः बहुबुद्धि उपयोगं कर्तुं न शक्नोति खलु तस्यापि उपयोगः भवेत् यणः प्रतिषेधो वाच्यः इति वार्तिकं लिखितं तस्यैव प्रत्याख्यानं भगवता कृतं यणः प्रतिषेधो वाच्यः इति वार्तिकं प्रत्याख्यातं संयोगान्तस्य लोपः कस्य भवति झलः एव भवति इति उक्तं झलो झलि इत्यतः झलीत्यपगर्ह्य किं करोति संयोगान्तस्य झलो लोपः इति वदति तर्हि यणः लोपः प्राप्नोति वा नैव प्राप्नोति झल एव लोपः अथवा अत्र संयोगान्तस्य लोपः एव न प्राप्नोति कुतः संयोगान्तस्य लोपः इति एकं पदं निमित्तीकृत्य प्रवर्तते यण् पदद्वयम् असिद्धं बहिरङ्गम् अन्तरङ्गे बहिरङ्गः भवति यण् अन्तरङ्गः लोपः अतः लोपे कर्तव्ये यणेव असिद्धः यण् नैव ज्ञायते एवं बहूनि कारणानि दत्वा वार्तिकं तु प्रत्याख्यातं परन्तु सर्वैरिदं बुध्यते वा सर्वैरिदं न बुध्यते अत एव दीक्षितेन्द्रः किं करोति यणः प्रतिषेधो वाच्यः इत्येव वदति तत् वार्तिकं स्वीकरोति अतः बहुकल्पनापेक्षया अत्रापि यथावद् व्याख्यानम् आवृत्त्या कृतमेव योग्यम् इति अस्ति ततः अग्रे मूलं किं प्रवर्तते एरनेकाचो संयोगपूर्वस्य इत्यत्र गतिकारकेतरपूर्वस्य
यण् नेष्यते इत्यस्ति। भाष्येदं वार्तिकम् अन्यथा अस्ति, प्रकृते तु एवं लिखितं। भवतां स्पष्टप्रतिपत्तिर्भवतु इति कृत्वा दीक्षितेन्द्रेण किं कृतं, वार्तिकं परिवर्त्य लिखितं गतिकारक इतरपूर्वस्य यण् नेष्यते। अर्थः कः सिद्धः, गतिकारकपूर्वस्य तु यणिष्यते इति सिद्धः। एवं खलु, गतिकारकपूर्वस्य तु यणिष्यते इत्ययमर्थः लब्धः। इतरपूर्वस्य नेष्यते इत्यस्य आशयः कः, पूर्वस्य तु इष्यते इत्यत्रैव खलु प्रतिपन्नं। तस्मात् गतिकारकपूर्वस्य तु तर्हि अवश्यं तदेव गमयितुं तानि उदाहरणानि दर्शयति। मया इदं वार्तिकं किञ्चित् अन्यथा कृत्वा भवतां बोधार्थं लिखितम्। गतिकारकपूर्वस्य तु अवश्यं यणा भवितव्यम् इत्येतदर्थमेव कथं तर्हि इति प्रश्नं करोति। भवन्तः वदन्तु, किं तत् कथं तर्हि, किं विवक्षितं दीक्षितेन्द्रस्य? कथं तर्हि, दुर्धियो वृश्चिकभियौ। कश्चित् वदतु, एतदपेक्षितं वा? मैक् ददातु, कश्चित् सम्यक् विवरणं करोतु। किमस्ति, प्रसङ्गः न ज्ञायते चेत् मया उक्त्वा फलं नास्ति। कः वदति? वदतु वदतु, कथं तर्हि? दुर्धियः इत्यत्र दुर् इत्यस्य गतिसंज्ञा वर्तते। दुर्धियः इत्यत्र गति अस्ति चेत् अवश्यं यण् भवति, भवेत्। भवेत्, परन्तु अत्र इयं कथम् इति प्रश्नः। वृश्चिकभियः इत्यत्र कारकं वर्तते वृश्चिक इति, तर्हि तत्रापि यणाभाव्यं। कथं कारकं वर्तते? कारकात् भीः, अर्थात् वृश्चिकात् भीः, कारकात् वृश्चिकात् भीः वृश्चिकभीः, दुस्थितादीः दुर्धीः इति। तर्हि तत्रापि यणाभाव्यं, यण् न कृतः इति शङ्का कृता। उत्तरं किं दत्तम्? उत्तरमपि तु दत्तं। भवता तेन वक्तव्यम्, अन्यथा अयं न गृह्णाति। अत्र दुर्धियः अस्य विग्रहः अस्ति, दुः स्थिताधिरीषाम्। अत्र दुः इति गतेः साक्षात् अन्वयः धियः इत्यत्र नास्ति। स्थिता इति मध्ये तत्र स्थिता इत्यस्मिन् अन्वयः, व्यवधानमस्ति। पश्चात् अत्रापि वृश्चिकभियः इत्यत्रापि वृश्चिक शब्दस्य बुद्धिकृतं वृश्चिकात् भियः इत्यत्र बुद्धिकृतम् उपादानत्वं स्वीक्रियते। अतः अत्रापि किं? वदतु वदतु, किं? वृश्चिकसम्बन्धी भीः इति षष्ठीमाश्रित्य समासः क्रियते। अथवा अपादानत्वं भीत्रार्थानां भयहेतुः इति सूत्रस्य प्रत्याख्यातं। सूत्रं प्रत्याख्यातं चेत् अपादानत्वं तर्हि वृश्चिकात् अपादानत्वम् अस्ति, परन्तु पञ्चमी तत्र अपादानत्वम् अस्ति, कारकत्वं नास्ति। कारकत्वं नास्ति। पञ्चमी अस्ति वा न? का पञ्चमी तर्हि? एषा का पञ्चमी? उपपदपञ्चमी, भीशब्दयोगे। अत्र वृश्चिक सम्बन्धी भी वृश्चिक भी अस्ति, न तु वृश्चिकात् भी अस्ति इति स्वीकृत्य अत्र कारकं नास्ति, ऐसा न भवति इति वदन्ति। कारकत्वम् अस्ति, तत्र अपादानत्वम् अस्ति वा नहि, वृश्चिक सम्बन्धी भी इति अस्ति। षष्ठी समासः इत्याशयः। पित्रार्थानां भयहेतुर्न, पञ्चमी भयेन इत्यपि न, षष्ठी शेषे षष्ठी इति। तत्र अर्थः एवं विवक्षितं वृश्चिक सम्बन्धी भीः भवति। तर्हि तस्य वाक्यस्य सः अर्थो वा? वृश्चिकाद् इति अर्थः नास्ति, वृश्चिकसम्बन्धी भी इत्यर्थः। तर्हि वृश्चिकस्य भीः वृश्चिकभीः इति वा? पश्यामः, अत्र विवृणोति स्वयं ग्रन्थकृत मम आशयः कः इति। मम दीक्षितेन्द्रस्य मूलकारस्य कः आशयः इति स्वयं वदति। भीत्रार्थानां भयहेतुः
भयहेतोरपादानसंज्ञा विधीयते। अत्र भाष्यकारेण किं कृतं, बुद्धिकृतम् अपादानम् इति किञ्चित् स्वीकृतं। बुद्धिकृतम् अपादानत्वं स्वीकृत्य भीत्रार्थानां भयहेतुः इति सूत्रं प्रत्याख्यात्। कथं, चोराद् बिभेति इति खलु उदाहरणं। वृश्चिकाद् बिभेति भवति। चोराद् बिभेति इत्यत्र अरण्ये कश्चित् गन्ता यदि चोरः मां पश्येत् तर्हि अवश्यं मम वस्तूनि अपहरेत् अथवा मां मारयेत् इति विचिन्त्य बुद्ध्या चोरं स्पृष्ट्वा, अदो गत्वा बुद्ध्या चोरं स्पृशति, चोरं स्पृष्ट्वा ततः पलायते, तर्हि अत्र बुद्धिः चोरं गत्वा ततः प्रत्यावर्तनं प्राप्नोति। तर्हि प्रत्यावृत्तिसन्दर्भे कः अवधिः, चोरः अवधिः इत्येवं स्वीकृत्य ध्रुवमपाये अपादानमिति सूत्रेणैव अत्र पञ्चमी भवितुं शक्नोति। अपादानसंज्ञया पञ्चमी शक्या, अतः एतानि सूत्राणि नापेक्षितानि इति भाष्यकारेण प्रत्याख्यानं कृतं। बहूनां सूत्राणां, यथा अध्ययनात् पराजयते, पराजयरसोढः, दुःखमध्ययनं दुर्धरञ्च। एकं तु शास्त्राध्ययनमेव दुःखं, तावदेव उपवेष्टव्यमित्येव दुःखं। कियद्वा पठ्यते, ओदनस्य अधः एव गच्छति, उपरि नैव आगच्छति। एवं खलु, जीर्णीभूतमेव गच्छति, पुनः न स्मर्यते। दुर्धरञ्च, तावदेव चेत् क्लेशो नासीत्। दुरुपचाराश्च गुरवः, दुष्टः गुरुः मम, अयं गुरुरेव दुष्टः, सम्यक् न पाठयति, तर्जयति, कार्याणि कारयति, अध्ययनपरमपि इदं पठित्वा आगच्छतु, अस्य कानि रूपाणि, एवं प्रश्नान् पृच्छति। दुरुपचाराश्च गुरवः, सा किं करोति, अतः तत्र गुरुरागच्छति इति इतः दृष्ट्वा दूरादेव गुरुं स्पृष्ट्वा नमस्कृत्य न गच्छति गुरुसमीपम्, इत एव नमस्कृत्य पलायते। तस्मात् ध्रुवमपाये अपादानमित्येव सिद्धम् इति उक्तं। तत्र तर्हि तत्सूत्रं तु नास्ति। तर्हि इदानीं ध्रुवमपाये अपादानमिति सूत्रं तु नास्ति। न किं, भीत्रार्थानां भयहेतुः इति सूत्रं तु नास्ति। बुद्धिकृतम् अपादानत्वं स्वीकृत्य तत् त्यक्तम्। अथापि तु अस्ति, तु पञ्चमी तु अस्ति, अपादाने पञ्चमी तु अस्ति। तर्हि एकः अत्र प्रथमस्य उदाहरणस्य विषयः कः, गतिकारक इतर पूर्वपदस्य यण् नैष्यते। गतिकारक भिन्नम् इतर शब्दस्य भिन्नः इत्यर्थः। इतरः पूर्वपदं यस्य, सः गतिकारकेतर पूर्वपदं, सः गतिकारकेतर पूर्वः, तादृशस्य इकारस्य इति विवक्षा। यण् कस्य भवति, इकारस्य। तर्हि गतिकारकेतरपदपूतः धात्ववयवः असंयोगपूर्वः अनेकाच्च यः इकारः, अनेकाद् यद्यङ्गं तस्य यः अन्त्यः इकारः, तस्य यण् पूर्वश्चेत् भवति, अन्यथा न भवति। गतिकारकपूर्वश्चेत् भवति, इतरपूर्वश्चेत् न भवति। दुर्धीः इत्यत्र यत्क्रियायुक्ताः प्रादयः तं प्रत्येव गत्युपसर्गसंज्ञाः इति नियमः। यत्क्रियायुक्ताः प्रादयः तं प्रत्येव गत्युपसर्गसंज्ञकाः। परिभाषेन्दुशेखरः पठितश्चेत् ननु प्रणिदापयति इत्यादौ यदागमास्तद्गुणीभूतास् इति परिभाषायाम् अस्य नियमस्य अवश्यम् अपेक्षा। यत्क्रियायुक्ताः प्रादयः तं प्रत्येव गत्युपसर्गसंज्ञकाः। किं क्रियायुक्तः अयं प्रादिः? स्थित ष्ठाधातुनिरूपितक्रियायुक्तः अयं प्रादिः, न तु धीशब्दनिरूपितः। तस्मादस्य उपसर्गत्वं वा गतित्वं वा नास्ति। तर्हि गतिकारकपूर्वत्वं तत्र अभावात्, गतिकारकपूर्वत्वाभावात् यण् न भवति दुर्धियौ समाहितम्। एकमेव उत्तरं तत्र समाधानं जातं। द्वितीये उत्तरद्वयं। किं किम् उत्तरद्वयम्? एकं वा षष्ठीसमासः अथवा मध्यमपदलोपिसमासः इति। तदर्थविवरणं न, सम्बन्धिनीभिः इति अर्थविवरणं न,
समासस्यैव दर्शनं सम्बन्धशब्दस्य लोपः अत्र द्रष्टव्यः मध्यमपदलोपि अयं समासः इति अथवा षष्ठी तत्पुरुषोऽयम् इति द्वयं दर्शयति तदेव मध्यमपदलोपः इत्युक्ते पूर्वसमासे उत्तरपदस्य लोपः त्रिपदसमासः इति स्वीक्रियते चेत् मध्यमपदलोपः यथा मुखनासिका वचनोनुनासिकः मुखद्वितीया नासिका मुखनासिका मुखसहाया इत्यर्थः सहायशब्दस्य लोपः कस्य लोपः उत्तरपदलोपो वा मध्यमपदलोपो वा मध्ये एव तु अस्ति शाखप्रियः पार्थिवः इति यदि उच्यते तर्हि कस्य लोपः प्रियः कुत्र अस्ति तदे शाकस्य प्रियः शाकप्रियः शाकप्रियश्चासौ पार्थिवश्च इति क्रियते चेत् पूर्वसमासे यदुत्तरपदं प्रिय इति तस्य लोपः विभज्य यदा कथ्यते तदानीं शाकप्रियः पार्थिवः इति मध्ये अस्ति सः तस्य लोपः इति व्यवह्रियते मध्यमपदलोपो अत्र द्रष्टव्यः इत्येव पङ्क्तिः दृश्यते उत्तरपदलोपः विभज्य समासे भवतु पङ्क्तिः पठित्वा एव पश्यामः किमस्ति भाष्यकृता हि बुद्धिपरिकल्पितम् अपायमाश्रित्य भित्रार्थानाम् इति सूत्रं प्रत्याख्यातम् परन्तु अपादानत्वं तु अस्ति ततश्च सम्बन्धमात्रविवक्षायां षष्ठी एव इति भावः सम्बन्धमात्रविवक्षायां षष्ठीम् आदृत्य अत्र समासः सूत्रमतेपि आह यदि सूत्रमस्ति किं सूत्रमस्ति भित्रार्थानां भयहेतुः इति सूत्रमस्ति सूत्रमस्ति चेत् मध्यमपदलोपो अत्र द्रष्टव्यः वृश्चिकसम्बन्धिनीभिः वृश्चिकभिः इति दर्शितम् मूले तथा विचारो नास्ति शब्दरत्नकारः किञ्चित् अत्र वदति किं विवृणोति सूत्रमते अपि इति भित्रार्थानां भयहेतुः इति सूत्रं कस्यचित् अयमपि पक्षः षष्ट्यां प्राप्तायां भित्रार्थानां भयहेतुः इति सूत्रम् आरभ्यते षष्ठी प्राप्ता तद्बाधनार्थं भित्रार्थानां भयहेतुः तर्हि सम्बन्धार्थे भित्रार्थानां भयहेतुः इति षष्ठ्यपवादः इत्यस्य कः अर्थः अपवादभूतानाम् उत्सर्गार्थकत्वम् इदानीमेव पठितम् अस्माभिः तर्हि उत्सर्गस्य कः अर्थः सम्बन्धो अर्थः उपपदविभक्तेः कः अर्थः उपपदविभक्तेः कः अर्थः उपपदविभक्तिशब्दस्य न उपपदविभक्तेः कः अर्थः सम्बन्धः इत्यर्थः कुतः षष्ठ्यपवादत्वात् सम्बन्धः इत्यर्थः अत्रापि सः चिन्तयति भित्रार्थानां भयहेतुः इति सूत्रं नास्ति चेत् किं प्राप्तं षष्ठी प्राप्ता अतः किं भवति तदभवादत्वेन अत्र भित्रार्थानां भयहेतुः इति सूत्रम् आरभ्यते सम्बन्धार्थे सम्बन्धमात्रं विवक्षितं चेत् वृश्चिकस्य भी बालकस्य सेवनं तत्र तु शक्यते बाल इदानीं यथा वैयाकरणस्य कः क्लेशः यत्र षष्ठी प्रयुज्यते तत्र दोषज्ञाने क्लेशः रामः नगरं गच्छति इति वाक्यमस्ति चेत् रामः नगरस्य गच्छति इत्यपि वाक्यं साधु नगरं गच्छति इत्येव वक्तव्यं नास्ति नगरस्य गच्छति इत्युच्यते चेदपि तत् वाक्यं साधु सम्बन्धे षष्ठी दोषो नास्ति अपेक्षितः अर्थः बुध्यते वा तदस्माकम् अपेक्षितं नास्ति वयं तु किं पश्यामः वाक्यं सम्यक् अस्ति वा वाक्यं तु सम्यगेव अस्ति अतः षष्ठीप्रयोगे योग्यायोग्यचिन्तने क्लेशो भवति अतः सा अत्र किं चिन्तयति भित्रार्थानामिति सूत्रं षष्ठीबाधनार्थम् इति वैतण्डिकतया ये वदन्ति वितण्डावादं ये इच्छन्ति वैतण्डिकाः वैतण्डिको नाम स्वपक्षस्थापनहीनः परपक्षखण्डनार्थमेव यः प्रवृत्तः तत्र वितण्ड स्वपक्षे किमपि किं नास्ति आधारभूतं वस्तु नास्ति तद् वक्तुं सः न जानात्यपि केवलं परपक्षं दूषयति सम्यक् नास्ति इति तादृशः कचित् अत्र वदति वृश्चिकभिः इत्यत्र सः किं वदति
षष्ठी प्राप्ता अस्ति तदपवादत्वेन भीत्रार्थानां भयहेतुः इति प्राप्नोति इति वदन्ति तत् सिद्धसूत्रमतेपि हा एतेन किं लब्धं ध्रुवोपाये अपादानमिति सूत्रेण यत् साध्यते तद् भीत्रार्थानां भयहेतु इत्यनेन न साध्यते अवगम्यते भीत्रार्थानां भयहेतुः इत्यनेन सम्बन्धे षष्ठी विधीयते संबंधे षष्ठी प्राप्ता तत्र पंचमी विधीयते इति तस्य आशयः अस्माकं न ध्रुवोपाये अपादानमित्यनेन तु किं क्रियते अपादाने पंचमी सम्पाद्यते कारकविभक्तिः तत्रापि सम्पाद्यते अत्रापि अपादानसंज्ञा अस्ति एव इति यः चिन्तयति तन्मते किमस्ति भीत्रार्थानां भयहेतुः इति सूत्रमस्ति भीत्रार्थानां भयहेतुः इति सूत्रम् अस्ति अस्ति चेत् तत्र किं भवेत् पंचमी भवेत् पंचमी भवेत् इत्युक्ते अपादानसंज्ञा सहिता भवेत् तर्हि तत् कारकं भवति कारकत्वे यण् स्यात् एवं खलु तर्हि वृश्चिकस्य भीः इति कर्तुमेव न शक्यते कुतः भीत्रार्थानां भयहेतुः इति कस्य अपवादः षष्ठ्यपवादः षष्ठ्यपवादः अस्ति चेत् षष्ठी भवति वा न भवति अतः वृश्चिकस्य भीः इति वक्तुं न शक्यते इति कश्चित् वदति वो अस्तु तर्हि वयं षष्ठीसमासं न स्वीकुर्मः मध्यमपदलोपि समासः अत्र स्वीकृतः वृश्चिकसम्बन्धिनी भीः इति कृत्वा द्वितीयम् उत्तरं दीक्षितेन्द्रेण प्रदर्शितम् एवं सूत्रमतेपि भीत्रार्थानां भयहेतुः इति सूत्रं षष्ठीबाधनार्थमिति वैतण्डिकतया ये वदन्ति तत्सिद्धसूत्रमतेपि इत्यर्थः वस्तुतः तत्सिद्ध वैतण्डिकानां मते भयहेतोरपादाने पंचमी या सिद्धा तन्मते इत्यर्थः वस्तुतः भयहेतुः इत्युक्त्या अस्य तृतीया बाधकत्वं बोध्यम् एतं षष्ठी अपवादभूतं न सूत्रमते इत्युक्ते सूत्रमस्ति इति ये चिन्तयन्ति तेषां मते सूत्रकारस्य मते न सूत्रमस्ति इति ये वैतण्डिकतया वदन्तः चिन्तयन्ति तेषां मते सूत्रकारस्य मते षष्ठ्यपवादः नास्ति खलु सूत्रकारस्य मते इदं सूत्रं षष्ठ्यपवादो नास्ति तर्हि इदं सूत्रं वस्तुतः कस्य अपवादः हेतौ इत्यस्य अपवादः हेतौ का विभक्तिः स्यात् तृतीया तां बाधित्वा अत्र भयहेतुः खलु हेतौ तृतीया प्राप्ता तद्बाधितुम् इदं सूत्रं वस्तुस्थित्या न तु षष्ठ्यपवादः इति निमेषद्वये इदं समापयामः अल्लोप यलोपविति कस्मिन् सखी शब्दे एव सखीम् इच्छति इत्यस्मिन् अर्थे सखीय इति प्रातिपदिकं निष्पादितं त्यजन्तम् एवं खलु अकृत्सार्वधातुकयोर्दीर्घः इति दीर्घं कृत्वा सखी क्यच सखीय इति निष्पन्नं ततः पुनः क्विपं कृत्वा अतो लोपः इति अकारस्य लोपः लोपोव्योर्वलि इत्यनेन यकारस्य लोपः सखी इति ईकारान्तशब्दः निष्पन्नः तस्य क्यच सुपात्मनः क्यचि कृते अकृत्सार्वधातुकयोरित्यनेन दीर्घः सखीय इति निष्पन्नं धातुरयं सनाद्यन्ता धातवः तस्मात् पुनः क्विप्च इत्यनेन क्विप् सखी व इति वर्तते सखीय व इति वर्तते क्विपि वकारः अवशिष्यते कियत्पर्यन्तं यकारलोपपर्यन्तं ततः अनन्तरम् अतः अतो लोपः इत्यनेन अकारस्य लोपः लोपोव्योर्वलि इत्यनेन यकारस्य लोपः सखी लोपेरप्रक्तस्य इति गते सखी इति निष्पन्नम् अत्र एकदेशविकृतम् अनन्यवत् पूर्वं ह्रस्वः आसीत् इदानीं दीर्घः स एव तु इकारः एकदेशविकृतस्य अनन्यत्वात् अयं सखिशब्दः तस्मात् अनङ्सौ इत्यादिकं सख्युरसम्बुद्धौ अनङ्सौ सर्वं कर्तव्यम् इति दीक्षितानाम् अभिप्रायः आसीत् तदेव विवृणोति अल्लोप यलोपविति न च परत्वात् इदानीं वेरप्रक्तस्य इत्येतत् परं लोपोव्योर्वलि इति पूर्वं तर्हि परत्वात् वेरप्रक्तस्य इत्येव खलु आदौ भवेत् भवता कथं यलोपः क्रियते इति वेरप्रक्तस्य इति स्यात् इति वाच्यं वेरप्रक्तलोपाद्धि वलिलोपः पूर्वविप्रतिषेधेन इति वार्तिककारोक्तेः किमुक्तं वेरप्रक्तलोपाद्धि वलिलोपः पूर्वविप्रतिषेधेन
अर्थात् अत्र किं विवक्षितं वलिलोपपर्यन्तं वेरवृत्तस्य इति न भवति इति वक्तव्यम् इति चर्चा आरब्धा। तदा पूर्वविप्रतिषेधः आश्रियते, परविप्रतिषेधः न। विप्रतिषेधे परं कार्यं न, विप्रतिषेधे अपरं कार्यमिति स्वीक्रियते। अपरं रूपं तु सूत्रं तु तदेव, एकः अवग्रहसहितः छेदः, अपरं कार्यमिति स्वीक्रियते। अपरं कार्यमित्यस्य पूर्वविप्रतिषेधः इत्यर्थः। तस्मात् किं लब्धम्? आदौ यलोपः, ततः परं वलोपः वेरवृत्तस्य। नानु एवं कर्तुं शक्यते खलु, स्थानिवद्भावः। तत्र शङ्का कृता। अचः परस्मिन् पूर्वविधौ परनिमित्तः अजादेशः स्थानिवत् स्यात्, स्थानिभूताद् अचः पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये। एवञ्च प्रकृतेऽपि परनिमित्तः क्विनिमित्तः अजादेशः अतो लोपः इति अकारलोपरूप आदेशः स्थानिवत् स्यात्, स्थानिभूताद् अकारात् पूर्वत्वेन दृष्टस्य यकारस्य लोपे कर्तव्ये इति चेत् क्वौ लुप्तं न स्थानिवत् इत्युक्तं। तदेव प्रसङ्गः स एव। तर्हि क्वौ लुप्तम् इत्यस्य कः अर्थः? क्विपरे, क्विप्रत्यये लुपि क्विप्ते, क्विप्रत्यये लुप्ते इति न। क्वौ लुप्तम् इत्यस्य क्विप्रत्यये लुप्ते इति न। अत्र तु लुप्तः नास्ति, वकारः इदानीमप्यस्ति। तर्हि क्वौ लुप्तम् इत्युक्ते क्विप्रत्यये परे लोपे कर्तव्ये, क्विप्रत्यये परे लोपे कर्तव्ये स्थानिवद्भावो न भवति। यकारस्य लोपः कर्तव्यः अस्ति, अतः स्थानिवद्भावः न भवति इति तदेव वृणीयते। नपुंसके भावेक्तः क्वौ लोपः इत्यर्थः। इदं सर्वं कुमारीमिच्छन् कुमारी इत्यत्रापि बोध्यम्। सत्यं खलु? कुमारीमिच्छति आत्मनः इत्यत्रापि तत्रापि केच् कृतः, ततः अग्रे क्विप् कृतः, रूपसिद्धिः समाना। तस्मात् इदं सर्वं तत्रापि बोध्यम्। एषा शङ्का तत्रापि कार्या, इदमेव उत्तरं तत्रापि कर्तव्यम्। अनन्यतया इति गौणत्वेपि अनङ्नित्वयोः प्रवृत्तेः उक्तत्वाच्च इति बोध्यम्। एकदेशविकृतम् अनन्यवत्। पूर्वं सखी, इदानीं सखी, एकदेशे एव विकारः। तस्मात् अनन्यत्वात् सर्वं कार्यं कर्तव्यम् इत्युक्तं। तदा प्रश्नः, गौणमुख्ययोर्मुख्यकार्यसम्प्रत्ययः यत्र सख्यर्थः प्रधानः तत्र सः मुख्यः, यत्र सख्यर्थस्य अप्राधान्यं तत्र सः गौणः। अत्र तु सखीम् आत्मना, सखायम् आत्मना इच्छति इत्यस्मिन् अर्थे अयं सखी शब्दः। एवं खलु? आत्मना इच्छति, इच्छार्थस्य उपसर्जनीभूतः जातः सख्यर्थः। एवं खलु? इच्छार्थस्य उपसर्जनीभूतः सख्यर्थः। उपसर्जनं नाम गौणं। गौणमुख्ययोः मुख्ये कार्यसम्प्रत्ययः। तर्हि इदानीं किं न भवेत्? गौणे अनङ्नित्वे न भवेताम् इति प्रश्ने गौणेऽपि इदं प्रवर्तते इति। गौणत्वेऽपि अनङ्नित्वयोः प्रवृत्तेः उक्तत्वाच्च इति दिक् इति बोध्यम्। अतः पुनः लिख्यते न च परत्वात् एवञ्च यलोपो दुर्लभः इति तस्य प्रश्नः। यदि आदौ वलोपः भवति, पुरतः वल् नास्ति, वलभावात् लोपो व्यर्वलि इति न स्यात्, सखीय इति खलु प्रातिपदिकम् इति पृच्छति, उत्तरं दत्तम्। कुतः? कुत्र? गौणमुख्यन्यायस्य एवं तु नास्ति। न, मूले एव प्रकृत्यादेशे एव प्रवृत्तिः दर्शिता परिभाषेन्दुशेखरे। अग्निशोमो माणवकौ इत्यत्र कश्चन अग्निवाचकः, कश्चन सोमवाचकः, देवताद्वन्द्वः नास्ति अत्र। अयं पुरुषः अग्निः, अयं पुरुषः सोमः चेत् तयोर्द्वन्द्वकरणसन्दर्भे ईदग्नेः सोमवर्णयोः इति न प्रवर्तते। गौणमुख्ययोर्मुख्ये कार्यसम्प्रत्यया इत्युक्तम् भवति। अत्र लोपोव्योहिति सूत्रे क्वा उपसंख्यानम् इति वार्तिकम्। तत्र क्विलुगुपधात्मसंपरनिर्ह्रासकुत्वेषु उपसंख्यानं कर्तव्यम् इति किञ्चित् वार्तिकम् आरब्धम्। तर्हि क्वौ उपसंख्यानं कुत्र? लोपोव्योर्वलि। लोपोव्योर्वलि इत्यत्र आदौ वकारस्य लोपः भवति चेत् यकारस्य लोपः न प्राप्नोति, तदर्थं तस्य लोपो भवति इति वक्तव्यम् इति किञ्चित् आरब्धम्। आदौ वेरवृत्तस्य इति गतं चेत् सखीय इत्येव अवशिष्यते। यकारस्य लोपं कथं कुर्मः? अतः किं करणीयं?
तत्रापि यकारस्य लोपो भवति इति उपसंख्यानं कर्तव्यं। क्विप् प्रत्यये परतः यलोपो भवति इति वक्तव्यं। लोपोव्यर्वलि इति सूत्रं क्विप् प्रत्ययः जातश्चेत् प्रवर्तते, पुरतः कश्चित् भवतु न वा भवतु, क्विप् प्रत्ययः अस्ति चेत् प्रवर्तते इति वक्तव्यमिति वार्तिककारः आरब्धवान्। विलुगुपधात्वचङ्पर निर्ह्रासकुत्वेषु इति किञ्चित् वार्तिकमस्ति। तर्हि यकारस्य लोपस्य निमित्तं नास्ति इति कृत्वा कथं भवितुमर्हति? परः कः? वेरप्रत्ययस्य इति परं विप्रतिषेधे परं खलु करणीयम्। मूले तथा व्याख्यातं, शब्दरत्नकारः तस्य विवरणं कुर्वन् अस्ति, कः प्रसङ्गः तस्य इति वार्तिकं। तस्य अपूर्वत्वापेक्षया कौ यथा लोपसिद्धिर्भवति तथा वक्तव्यम् इत्यर्थः। सा च पूर्वविप्रषेधेन इत्याशयेन एव मुक्तम् इति बोध्यम्। अर्थात् तद्वार्तिकं न स्वीकर्तव्यं, पूर्वविप्रतिषेधः आदर्तव्यः इत्युक्तम्। गौणत्वेपि इच्छा कर्तृरूपार्थेषु कर्तृरूपार्थे किमस्ति अर्थं प्रति उपसर्जनत्वेपि इत्यर्थः। सख्यर्थस्य उपसर्जनत्वेपि अनङ्नित्वे भवतः इति योजनीयम् भवतु। ततः अग्रे ख्यत्यात् परस्य इति विचारः किञ्चित् दृष्ट्वा आगच्छन्तु। ख्यत्यात् परस्य खितिशब्दाभ्यां खितिशब्दाभ्यां कृतयणादेशाभ्याम् इत्युच्यते। अयमर्थः किमर्थं स्वीकृतः, कथञ्च स्वीकृतः इति दृष्ट्वा आगच्छन्तु। ख्यत्यात् ख्य इति किमर्थं निर्देशः? खितिपरस्य इति वक्तुं शक्यते स्म। ख्य इति किमर्थं कृतं? तद् दीर्घस्य ह्रस्वस्य च ग्रहणार्थम् इत्युक्तं। किं तस्य प्रयोजनमिति दृष्ट्वा आगच्छन्तु। मूलेव अस्ति। अस्तु। भाष्यकारं पतञ्जलिं पाणिनिसूत्रकारं च